जातवेदसे सुनवाम सोममरातीयतो निदहाति वेदः सनः परिषदि दुर्गाणि विश्वा नावेव सिन्धुं दुरिताद्यग्निः ताम् अग्निवर्णां तपसां ज्वलन्तीं वैरोचनीं कर्मफले जुजुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयाणव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्य पृथ्वी बहुलान उर्वी भवातोकायतनयाय शम्योः विश्वानिनो रुद्रः जातवेदसिन्धुन्नना वादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमात्सदस्तात् सनपरिषदि दुर्गाणि विश्वाक्षा मध्येवो अतिदुरिताद्यग्निः प्रज्ञोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यस्य सत्सि स्वाञ्च आग्ने तनुवं किप्रयस्वास्मभ्यं च सौभगमाय जस्व गोभिर्जुष्टमयि जोनिशक्तिं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि सम्भसानो वैष्णवीं लोकयमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्।